वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवद्भ्यः सर्वेभ्यः ईपीजी पाठशाला परियोजनायां स्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य अन्यतमस्मिन् वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। इदानीं भवद्भ्यः सर्वेभ्यः शब्दरत्न व्याख्या सहिते प्रौढमनोरमा इत्याख्ये ग्रन्थे भट्टोजीदीक्षित विरचिते अन्योन्याश्रय दोषः तत्परिहारश्च इत्यमुं विषयमधिकृत्य अहमत्र प्रतिपादयामि। अस्मिन् पाठ्यांशे मुख्याः अंशाः वर्तन्ते। अन्योन्याश्रय दोषोद्भवः कथम् इति विषयः, अन्योन्याश्रय दोष परिहारः कथं कृतः इत्ययं विषयः, तृतीयो भवति अन्योन्याश्रय दोष परिहारायोक्ताः अन्ये उपायाः, चतुर्थः विषयः भवति अन्योन्याश्रय दोष परिहाराय उक्तेषु उपायेषु दोषः गौरवता च। इमान् विषयान् अधिकृत्य अत्र अहं प्रतिपादयामि। हलन्त्यम् आदिरन्तेन सहेता इत्इमे द्वे सूत्रे वर्तेते। अनयोः सूत्रयोः अन्योन्याश्रय दोषः वर्तते। को नाम अन्योन्याश्रय दोषः इति चेत् उच्यते हलन्त्यम् इति सूत्रार्थज्ञानम् आदिरन्तेन सहेता इति सूत्रार्थज्ञानाधीनम् अस्ति। एवम् आदिरन्तेन सहेता इति सूत्रार्थज्ञानं हलन्त्यम् इति सूत्रार्थज्ञानाधीनम् अस्ति। अयमेव अन्योन्याश्रय दोषः इति कथ्यते। एवं च तत्परिहारः कथम् इति अत्र सिद्धान्तपक्षम् आदौ कथयामि। हलन्त्यम् इति सूत्रम्। अस्मिन् सूत्रे उपदेशे अजनुनासिकयित् इत्यस्मात् सूत्रात् उपदेशे इति पदम् इत् इति पदञ्च अनुवर्तते। हलन्त्यम् इत्यस्मिन् सूत्रे द्वे पदे वर्तेते, हल् अन्त्यम् इति च। उपदेशे अन्त्यं हल् इत् स्यात् इत्यस्य सूत्रस्य अर्थः सम्पद्यते। इदानीं तर्हि प्रश्नः जायते, को नाम उपदेशः इति। धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इत्यनया कारिकया उपदेशाः के इति प्रस्तुताः वर्तन्ते। उपदिश्यते अनेन इति उपदेशः इति करणव्युत्पत्त्या उपदेशणक्रियायां ये करणभूताः ते अत्र उपदेशशब्देन बोध्यन्ते। तथा च धात्वादीनां शास्त्रोपदेशने करणत्वात् अत्र उपदेशशब्देन एते सर्वेपि गृह्यन्ते। तथा च उपदेशे वर्तमानानाम् अन्तिमहल्वर्णानाम् इत् इति नाम भवति अनेन सूत्रेण। तर्हि अस्मिन् वाक्ये हल् शब्दस्य अर्थः कः इति संशयः अस्माकं मनसि जायते। को नाम हल् इति। हलन्त्यम् इत्यस्मात् सूत्रात् प्राक् पाणिनिना हल् नाम किम् इति नोक्तम्। अर्थात् हल् वर्णा के इति पाणिनिना कुत्रापि उपदेशः न दत्तः। एवं सति तेषां हल्वर्णानाम् उपदेशनं विनैव तेषाम् इत्संज्ञा विधानं तु सुतराम् अयुक्तं भाति। वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणम् इत्यतः अस्मिन् वाक्ये हल्पदार्थज्ञानाभावात् हलन्त्यम् इति सूत्रवाक्यार्थश्च सुतरां न जायते। अतः हल्पदार्थज्ञानं केन सिद्ध्यति इति वयम् आलोचयामश्चेत् तत्पदार्थज्ञानं हल्पदार्थज्ञानं आदिरन्तेन सहेता इति सूत्रेण जायते। हल् इति कश्चन प्रत्याहारः। प्रत्याहाराश्च आदिरन्तेन सहेता इति सूत्रेण जायन्ते। को अर्थः अस्य सूत्रस्य? आदौ अस्य सूत्रस्य पदविभागं पश्यामः। आदिः अन्त्येन सह इता इति अत्र पदविभागः द्रष्टव्यः। अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति तदर्थः।
अन्त्येन इत्सम्यकेन सहितः यः आदिमः वर्णः तद्वारा यत् स्वरूपं लभ्यते तत् स्वरूपं काचित् संज्ञा भवति। सा संज्ञा कस्य इति प्रश्ने जाते अंतिम इत्सम्यक वर्णादिम वर्णयोर्मध्ये ये वर्णाः पतिताः दृश्यन्ते तेषां समेषाम् इयं संज्ञा भवति इत्युत्तरम् आयाति। एतत् सूत्रस्यापि वाक्यार्थः अपूर्ण एव। अस्मिन् वाक्ये इत्पदार्थः अज्ञातः वर्तते। पूर्वोक्तवत् वाक्यार्थज्ञानं प्रति पदार्थज्ञानस्य कारणत्वात् इत्पदार्थज्ञानाभावात् आदिरन्तेन सहेता इति सूत्रवाक्यार्थश्च अनुपपन्न एव वर्तते। हल् इति प्रत्याहारः साधनीयश्चेत् कथमयं प्रत्याहारः साधनीयः? लकारस्य इत्संज्ञायां सत्यां स च इत्सम्यकः लकारः हयवर् सूत्रस्थ हकारेण यदा युक्तो भवति तदानीं हल् प्रत्याहारः सिद्ध्यति। परन्तु हल् सूत्रे यो लकारः तस्य इदानीम् इत्संज्ञा नास्ति। कारणं तत्र लकारः हल् प्रत्याहार प्रविष्टो वा न वा इति संशयः। यदि सः हल् प्रत्याहार प्रविष्टश्चेत् तदानीं लकारस्य इत्संज्ञा, लकारस्य इत्संज्ञायां सत्यामेव हकारेण सह युज्येत स च लकारः। इत्थम् आदिरन्तेन सहेता इति सूत्रे विद्यमान इत्पदार्थज्ञानं केन सिद्ध्यति इति वयम् आलोचयामश्चेत् हलन्त्यमिति सूत्रेण जायते। यतोहि तेनैव सूत्रेण इत्संज्ञाया विधानात् हल् वर्णानाम्। एवञ्च हलन्त्यं सूत्रवाक्यान्तर्गत हल् पदार्थज्ञानम् आदिरन्तेन सहेता सूत्रवाक्यार्थज्ञानाधीनमस्ति। एवं आदिरन्तेन सहेता वाक्यांतर्गत इत्पदार्थज्ञानं हलन्त्यमिति सूत्रवाक्यार्थज्ञानाधीनं वर्तते। एवञ्च आदिरन्तेन सहेता इति सूत्रार्थज्ञानं हलन्त्यमिति सूत्रार्थज्ञानाधीनं, हलन्त्यमिति सूत्रार्थज्ञानम् आदिरन्तेन सहेता इति सूत्रार्थज्ञानाधीनम् अस्ति इति कारणात् हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः अन्योन्याश्रयदोषः वर्तते। अयम् अन्योन्याश्रयदोषः कथं परिह्रियते इत्यमुं विषयमधिकृत्य इत उच्यते। कथं परिह्रियते अयं दोषः? हलन्त्यम् इति सूत्रं पाणिनिना सकृदेव उपदिष्टं, तच्च सूत्रम् इदानीम् आवर्तते। तस्य सूत्रस्य अर्थः कः? आवृत्तस्य तस्य सूत्रस्य अर्थः कः इति वयम् आलोचयामश्चेत्, वयं पश्यामश्चेत् तदुच्यते अग्रे। अस्मिन् सूत्रे एकमेव पदं वर्तते, हलि अन्त्यं हलन्त्यम् इति। सप्तमी तत्पुरुषसमासः अत्र आश्रियते। सप्तमी शौण्डैः इत्यत्र सप्तमीति योगविभागात् सप्तम्यन्तस्य समर्थेन सुबन्तेन समासविधानात् हलि इति सप्तम्यन्तस्य समर्थेन सुबन्तेन अन्त्यमिति सुबन्तेन समासो भवति। हलन्त्यम् इति एकं पदं जायते। एवञ्च हलन्त्यम् इत्यस्य सूत्रस्य अर्थो भवति हल् इति सूत्रे अन्त्यमित् स्यादिति। तर्हि हल् इति सूत्रं कुत्र वर्तते? 14 माहेश्वरसूत्रेषु यद् अन्तिमं सूत्रं वर्तते हल् इति, तस्य वर्णः यः वर्तते लकारः, तस्य इत्संज्ञा सिद्ध्यति अनेन सूत्रेण। एवञ्च अत्र विद्यमानस्य लकारस्य इत्संज्ञायै तस्य हल् संज्ञा अपेक्षते इति निर्बन्धो नास्ति। एवञ्च हल् संज्ञाम् अनुपजीव्यैव हल् सूत्रे वर्तमानस्य लकारस्य इत्संज्ञा सिद्धा। एवञ्च आवृत्तेन हलन्त्यमिति सूत्रेण माहेश्वरसूत्रस्थस्य हल् सूत्रस्य अन्तिमवर्णस्य लकारस्य इत्संज्ञा हल् संज्ञाम् अनुपजीव्यैव सिद्धा वर्तते। अतः हल् सूत्रस्थस्य लकारस्य इत्संज्ञा सिद्ध्युत्तरम् आदिरन्तेन सहेता इति सूत्रसहकारेण हल् प्रत्याहारः सिद्ध्यति। इदानीं लकारस्य इत्संज्ञा लब्धा। तेन इत्संज्ञकेन लकारेण आदिमः हयवरत् सूत्रे वर्तमानः हकारः युज्यते, हल् इति स्वरूपं लभ्यते। इदं स्वरूपं काचित् संज्ञा। केषां संज्ञा? हकार लकारयोर्मध्ये ये वर्णाः पतिताः तेषां सर्वेषां हल् इति संज्ञा। तथा च हायबार लङ्यमङ्गण झ भ घ ढ ध जब गड द खप चटत चटत क प श स स ह इत्येतेषां समेषां वर्णानां हल् इति संज्ञा सिद्धा भवति। तर्हि हल् प्रत्याहारे के वर्णाः प्रविष्टाः इति इदानीं स्पष्टं ज्ञातम्।
ततः परं पाणिनिना उपदिष्टं यत् सूत्रं हलन्त्यमिति तेन सूत्रेण उपदेशे वर्तमानानाम् अन्तिम हल्वर्णानां इत्संज्ञापि सुलभः। ऐवुन् इति कश्चन उपदेशः, तत्र नकारः वर्तते, सः च हल् प्रत्याहारे प्रविष्टः। ज्ञामाङ्गणनम् इत्यस्मिन् सूत्रे नकारः प्रविष्टः वर्तते, तस्य हल् संज्ञा वर्तते, अन्ते च वर्तते। अतः हलन्त्यम् इति सूत्रेण उपदेशे अन्त्यं हल् स्यात् इत्यर्थकेन हलन्त्यम् इति सूत्रेण पाणिनिना उपदिष्टेन सूत्रेण नकारस्य इत्संज्ञा सिद्धा। एवं ऋलुक् एवोङ् अयौच् इति अन्येषु सूत्रेषु वर्तमानानाम् अन्तिम हल् वर्णानाम् इत्संज्ञा सिद्ध्यति। अत्र अपरोपि विषयः कश्चन ध्येयः, यस्तावत् तर्हि प्रथमः सिद्धप्रत्याहारस्तावत् हल् प्रत्याहार एव। हल् प्रत्याहार सिद्ध्युत्तरमेव चकारस्य इत्संज्ञा सेत्स्यति। अच् प्रत्याहार सिद्धये चकारस्य इत्संज्ञा वक्तव्या। चकारस्य इत्संज्ञा तावत् हलन्त्यमिति सूत्रेणैव सिद्ध्यति। अतः हल् इति प्रत्याहारे सिद्धे एव चकारस्य इत्संज्ञाया संभवात् प्रथमः सिद्धः प्रत्याहारः हल्, तदुत्तरमेव अन्ये प्रत्याहाराः सिद्ध्यन्ति इत्ययं विषयोऽपि अत्र अवश्यं ज्ञातव्यः वर्तते। तथा च हलन्त्यमिति सूत्रावृत्त्या हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः यः अन्योन्याश्रयदोषः उद्भावितः सः परिहृतो दृश्यते। इतः परम् अन्योन्याश्रयदोषपरिहाराय अन्येपि उपायाः केचन उक्ताः वर्तन्ते। तान् उपायान् उक्त्वा तेषु उपायेषु कः दोषः अस्ति च अत्र प्रतिपादयामि। अन्योन्याश्रयदोषपरिहाराय द्वौ उपायौ प्रोक्तौ वर्तेते अत्र। अथ प्रथमः उपायः हलन्त्यम् इति सूत्रस्य हल् पदस्य तन्त्रनिर्देशो वा एकशेषनिर्देशो वा आवृत्तिर्वा अस्तु इति। तर्हि प्रश्नः जायते, को नाम तन्त्रनिर्देशः इति। उच्चरितस्य एकस्य शब्दस्य अनेकार्थपरत्वमेव तन्त्रनिर्देशः इत्युच्यते। यथा अक्षान् पश्य इति वाक्यं वर्तते, अत्र अक्षशब्दः सकृदेव उच्चरितः वर्तते, तथापि सः अक्षशब्दः नानार्थकः। तत्र यथा देवनाक्ष रथाक्ष बिभीतकाक्ष बोधकत्वम् अस्य अक्षशब्दस्य वर्तते, तथा च अक्षान् पश्य इत्यत्र देवनाक्षकर्मकदर्शनं रथाक्षकर्मकदर्शनं बिभीतकाक्षदर्शनं च त्रयमपि बोध्यते अत्र अक्षशब्देन इति अयं तन्त्रनिर्देशस्य एकम् उदाहरणं। तथा इहापि हल् शब्दे तन्त्रनिर्देशः स्वीक्रियते। द्वितीयः उपायः हल् पदे समाहारद्वन्द्वनिर्देशः। नेक्स्ट अथ प्रथम उपायम् अधिकृत्य किञ्चित् विश्लेषतया अत्र पश्यामः। हलन्त्यम् इति सम्पूर्णस्य सूत्रस्य आवृत्तिः मास्तु, तद् एकदेशस्य आवृत्तिरस्तु अथवा तन्त्रनिर्देशो वा अस्तु इत्याक्षेपः। एवम् अल्पेन आयासेनैव यद्ययं दोषः परिहर्तुं शक्यः, तर्हि किमर्थं सम्पूर्णस्य सूत्रस्य आवृत्तिः इति अत्र विचारः आरभ्यते। कथं तदेकदेशस्य आवृत्त्या वा तन्त्रनिर्देशेन वा एकशेषेण वा अयं दोषः परिहर्तुं शक्यः इति प्रतिपाद्य सम्पूर्णसूत्रावृत्तिं विना तदेकदेशस्य भागस्य वा आवृत्त्या वा हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः यः अन्योन्याश्रयदोषः वर्तते तत्परिहाराय हलन्त्यमिति सम्पूर्णस्य सूत्रस्य आवृत्तिः कृता। तत्तावत् गौरवं। तत्र तदेकदेशस्य हल्पदस्य आवृत्त्या वा तन्त्रनिर्देशेन वा अथवा एकशेषनिर्देशेनैव वा एतद्दोषपरिहारसम्भवे सम्पूर्णसूत्रस्य आवृत्तिः गौरवग्रस्ता, अतः सः उपायः त्याज्यः इत्युच्यते। हलन्त्यमिति इति सम्पूर्णसूत्रस्य आवृत्तिर्मास्तु, तर्हि कथं तद् एकदेशस्य आवृत्त्या अयं दोषः परिह्रियते इति अत्र प्रतिपाद्यते। एकस्य हलन्त्यम् इत्यत्र हल्पदे आवृत्ति क्रियते, हल् हल् अन्त्यम् इति। एकस्य हल् शब्दस्य प्रत्याहारपरत्वम्, अपरस्य हल् शब्दस्य हस्यल् हल् इति षष्ठी तत्पुरुषसमासः आश्रीयते। तस्य हल् शब्दस्य हकारसमीपवर्ती लकारः इत्यर्थः। हकारस्य समीपे
कुत्र लकारः अस्ति इति वयम् आलोचयामश्चेत् तत्र हल् इति सूत्रे एव हकार समीपे लकारः दृश्यते। हस्य लि हल् इति यः षष्ठी तत्पुरुष समासः कृतः तत्र षष्ट्याः सामीप्यम् अर्थः भवति। एवं च कृतषष्ठी तत्पुरुष समासस्य हल् शब्दस्य हकार समीपवर्ति लकारः इत्यर्थात् हकार समीपे लकारः हल् सूत्रे एव दृश्यते इति कारणात् हल् सूत्रे विद्यमानस्य लकारस्य इत्संज्ञा सिद्धा भवति। विना हल् संज्ञाया ज्ञानं विनैव। इत्थं हल् सूत्रस्थस्य लकारस्य इत्संज्ञा हल् संज्ञाम् अनाश्रित्यैव सिद्धा वर्तते। ततः पश्चात् आदिरन्तेन सहेता इति सूत्रेण हल् संज्ञा सिद्धा भवति। इदानीं लकारस्य इत्संज्ञा लब्धा, तेन लकारेण आदि हयवरट् इत्यत्र हकारः युज्यते, हल् संज्ञा च सिद्धा भवति। तदुत्तरम् अन्यः यः हल् शब्दः वर्तते प्रत्याहारपरः, तस्यापि अन्त्यशब्दे अन्वयात् उपदेशे अन्त्यं हल् स्यात् इत्यर्थलाभात् तस्माद् वाक्यात् अन्येषां हल् वर्णानाम् उपदेशे वर्तमानानाम् इत्संज्ञा च सिद्ध्यति। एवञ्च हलन्त्यमिति सम्पूर्णसूत्रावृत्तिं विनैव तद् एकदेशस्य हल् शब्दस्य आवृत्त्या एव हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः अन्योन्याश्रयदोषः परिह्रियते। अथ द्वितीयः उपायः। हलन्त्यम् इत्यत्र हल् पदे समाहारद्वन्द्वनिर्देशः स्वीक्रियते। हल् च लि च अनयोः समाहारः हल् इति। तथा च अत्र अन्त्यपदम् उभयत्र हलि च सम्बध्यते, लकारे च सम्बध्यते। तेन अस्य सूत्रस्य अयमर्थो भवति उपदेशस्थस्य अन्तिम हल् वर्णस्य अन्त्यलकारस्य च इत्संज्ञा इति। इत्थं हल् सूत्रे एव लकारस्य अन्तिमत्वात् हल् सूत्रस्थस्य लकारस्य इत्संज्ञा अनुपजीविका सति सिद्धा भवति। ततः पश्चात् आदिरन्तेन सहेता इति सूत्रेण हल् संज्ञा पूर्वोक्तवत् सिद्ध्यति। तदुत्तरम् उपदेशे वर्तमानानां हल् वर्णानाम् इत्संज्ञा हलन्त्यमिति सूत्रेणैव सिद्धा भवति। एवञ्च हलन्त्यमिति सूत्रावृत्तिं विना हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः अन्योन्याश्रयदोषः परिहृतः। द्वितीये उपाये काचित् शङ्का उदेति। द्वितीयः उपायस्तावत् हल् शब्दे समाहारद्वन्द्वनिर्देशः उक्तः। यदि द्वन्द्वसमासः क्रियते चेत् तत्र अवश्यं पदद्वयं भवेत्। तर्हि कः समासः कृतः? हल् च लि च इति अनयोः समाहारः इति समाहारद्वन्द्वः कृतः। पूर्वपदं तावत् हल् इति पदम्, उत्तरपदं तावत् लि इति पदम्। तर्हि यदा अनयोः समासः क्रियते तर्हि पदद्वयमपि समासे श्रूयेते। परन्तु अत्र तथा समासे उत्तरपदं यद्वर्तते लि इति तत्पदं समस्ते पदे न श्रूयते। हलन्त्यम् इत्यत्र एक एव लकारः श्रूयते। स च लकारश्च हल् शब्दावयवो भवति। अतः सः लकारः अतिरिक्तः यः वर्तते तस्य श्रवणं किमर्थं न इति प्रश्नः मनसि जायते। यदि समासः क्रियेत तर्हि लकारस्य श्रवणेन भाव्यं, परन्तु नास्ति स च लकारः, तस्य कारणं किम् इति आशंका मनसि जायते। तस्य समाधानमुच्यते स च लकारः संयोगान्तस्य लोपः इति सूत्रेण लुप्तो वर्तते। अतः तस्मिन् सूत्रे लकारः अतिरिक्तः न श्रूयते यत्तावत् उत्तरपदम् आसीत्। अतः लकारद्वय श्रवणप्रसङ्गश्च नास्ति अत्र। एवं च किं सिद्धं? पूर्वोक्ताभ्याम् उपायाभ्यां हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः अन्योन्याश्रयदोषः परिहृतो वर्तते। अतः इत्थं लघुभ्याम् उपायाभ्यामेव दोषे परिहृते सति हलन्त्यमिति सम्पूर्णस्य सूत्रस्य आवृत्तिः मास्तु इति आहत्य सम्पूर्णसूत्रावृत्तिपक्षः अत्र पूर्वपक्षिणा खण्डितः वर्तते। तथा च सम्पूर्णसूत्रस्य आवृत्तिरूपोपायस्य अन्योन्याश्रयदोषपरिहारे गौरवग्रस्तत्वात् स च उपायः त्यक्तव्यः। लघुभूतौ पूर्वोक्तौ उपायौ एव आश्रयितव्यौ इति चेत् न। पूर्वोक्तयोः उभयोरपि उपाययोः दोषग्रस्तत्वात्। कः दोषः अस्ति तयोः उपाययोः इति एतत् सर्वम् अग्रे निरूप्यते। अन्योन्याश्रयदोषपरिहारभूते उपायद्वये दूषणम् इत ऊर्ध्वम् अभिधीयते। प्रथमे उपाये दूषणाभिधानम्। प्रथमः उपायस्तावत्
हल् पदस्य आवृत्तिः। तत्र एकं हल् पदं तावत् प्रत्याहारपरम्, अपरं हल् पदं तावत् हस्य ल हल् इति षष्ठी तत्पुरुष समासाश्रयनेन हकार समीपवर्ती लकारपरञ्च वर्तते। तथा च द्वितीयेन हल् पदेन हकार समीपवर्ती लकारस्य इत्संज्ञा सिद्धा वर्तते। इत्थं रीत्या हकार समीपवर्ती लकारस्य इत्संज्ञां सम्पाद्य ततः परम् आदिरन्तेन सहेता इति सूत्रसञ्चारेण हल् प्रत्याहारञ्च सम्पाद्य अयं दोषः परिहृतो वर्तते। अस्मिन् उपाये कश्चन दोषः वर्तते। कः दोषः इति चेत् अत्र यः षष्ठी तत्पुरुष समासः कृतः सः युक्तो न भाति। यतः हस्य ल हल् इत्यत्र षष्ठी तत्पुरुष समासः कृतः, तत्र षष्ट्याः सामीप्यमर्थः इत्युक्तम्। अतएव हकार समीपवर्ती लकारः इत्यर्थः लब्धः। अतएव हल् सूत्रे लकारस्य हकार समीपे दर्शनात् तत्र विद्यमानस्य लकारस्य इत्संज्ञा सिद्धा। परन्तु षष्ट्याः सामीप्यार्थकत्वं सुतराम् अयुक्तम्। यदि षष्ट्याः सामीप्यमप्यर्थः स्यात् तर्हि ब्राह्मणस्य कम्बलः इत्यस्माद् वाक्यात् ब्राह्मण समीपवर्ती कम्बलः इति बोधो जायेत, यस्तावत् सुतराम् अनुभव विरुद्धो वर्तते। न तावत् एतावन्मात्रं चित्राः गावः अस्य इति बहुव्रीहि समासेपि चित्राणां गवां समीपवर्ती यः कश्चन वृक्षादिः प्रतीयेत, परन्तु तथा तु बोधो नास्ति लोके कुत्रापि। अतः षष्ट्याः सामीप्यरूपार्थः नैव स्वीकर्तुं शक्यते। अतः षष्ट्याः सामीप्यार्थकत्वस्य अनुपपन्नत्वात् हस्य ल इति सामीप्यार्थकषष्ट्यन्तेन समासश्च नोपपद्यते। एतदेव अस्ति प्रथमे उपाये दोषः। किञ्च तदस्य अस्ति अस्मिन्निति मतुप् इति सूत्रे अस्तिमान् इति रूपसिद्धये अस्ति शब्दस्य क्रियावाचकत्वं परित्यज्य तस्य तिङन्तप्रतिरूपकाव्ययत्वं स्वीकृतम्। तस्मिन् पक्षे सत्तार्थक अस्त्यर्थः सूत्राणन्तर्भूतो भवति। एवं च तस्मिन् पक्षे धनम् अस्मिन् अस्य अस्ति इत्यर्थे सूत्राणन्तर्भूत सत्तार्थक अस्त्यर्थेपि यथा मतुप्रत्ययः भवति, तथा गावः सन्ति अस्य अनन्तराः इत्यर्थे सूत्राणन्तर्भूत आनन्तर्यार्थे मतुप्रत्ययः नैव भवितुमर्हति। किञ्च अनन्तराः गावः अस्य सन्ति इत्यर्थे तदस्यास्त्यस्ति मतु अस्मिन्निति मतुप् इति सूत्रेण मतुप्रत्ययः आशङ्कितः। परन्तु विशेषणानां वृत्तिर्न वृत्तस्य वा विशेषणयोगो न इति गवाम् अनन्तरशब्दार्थसापेक्षत्वात् सामर्थ्याभावात् मतुप्रत्ययो वारितः अत्र। यदि षष्ट्याः सामीप्यार्थकत्वं स्यात् तर्हि अस्य अस्ति इत्यर्थस्य मतुबर्थकत्वात् मतुपः तस्मिन्नर्थे विधानात् तस्य च प्रत्ययार्थकत्वेन असामर्थ्यशङ्का एव असङ्गता स्यात्। यतोहि प्रत्ययार्थत्वात् वृत्तस्य विशेषणयोगो न इत्युक्तत्वात् अथवा विशेषणानां वृत्तिर्न इत्युक्तत्वात् अत्र समास मतुप्रत्यय योग्यस्य तस्य गोशब्दस्य न किंचित् विशेषणयोगात् गोशब्दात् मतुप्रत्ययः भवितुम् अर्हत्येव। तर्हि अस्मात् भाष्यात् किं प्रतीयते? सामीप्यं षष्ट्यर्थो न इति प्रतीयते। अतः प्रथमः यः उपायः उक्तः केवल हल्पदावृत्या अन्योन्याश्रयदोषः परिहर्तुं शक्यः इति तदयुक्तो भाति। तत्र हस्य ल इत्यत्र षष्ठी तत्पुरुषसमासः अयुक्तो भवति सामीप्यस्य षष्ट्यर्थकत्वाभावा इति। अतः अयं प्रथमः उपायः त्याज्यः भवति। अथ द्वितीयस्मिन् उपाये दूषणमुच्यते। द्वितीयस्मिन् उपाये द्वौ दोषौ दृश्येते, येन अयं पक्षः त्यज्यते। द्वितीयस्मिन् उपाये हलन्त्यम् इत्यत्र हल्पदे समाहारद्वन्द्वनिर्देशः आश्रीयते। हल् च ल च अनयोः समाहारः हल् इति। तथा च अत्र अन्त्यपदम् उभयत्र हलि लकारे च सम्बध्यते। तेन अस्य सूत्रस्य उपदेशस्तस्य अन्तिम हल्वर्णस्य अन्त्यलकारस्य च इत्संज्ञा स्यादित्यर्थः सम्पन्नः। इत्थं हल् सूत्रे एव लकारस्य अन्तिमत्वात् हल् सूत्रस्थस्य लकारस्य इत्संज्ञा सिद्धा भवति। तत्रैव समासे हल् शब्दस्य ल शब्देन द्वन्द्वसमासः, तत्रैव समासे
हल शब्दस्य लिशब्देन द्वन्द्वसमासाश्रयणे समस्तपदे अतिरिक्तलकारस्य श्रवणं तु संयोगान्तस्य लोप इति सूत्रेण लकारस्य लोपेन वारितः। अतः सूत्रे अस्मिन् लकारः अतिरिक्तः न श्रूयते इत्युक्तम्। अत्र संयोगान्तस्य लोपः इति सूत्रेण लकारस्य लोपः भवितुं नार्हति। कारणम् अत्र किमस्ति इति पश्यामश्चेत् शुद्ध्युपास्यः इत्यादौ यणः लोपवारणार्थं वार्तिककृता वार्तिकम् आरब्धं दृश्यते यणः प्रतिषेधो वाच्यः इति। अस्य अयमर्थः संयोगान्तस्य यणः लोपो न भवति इति। लकारस्य यन् प्रत्याहारे प्रवेशात् अत्र लकारस्य लोपः नैव स्यात्। तथा च संयोगान्तस्य लोपः इति सूत्रेण लकारस्य लोपः अत्र भवितुं नार्हति। कारणमत्र तु शुद्ध्युपास्यः इत्यादौ यणः लोपवारणार्थं वार्तिककृता वार्तिकम् आरब्धं दृश्यते यणः प्रतिषेधो वाच्यः इति। तस्य अयमर्थः संयोगान्तस्य यणः लोपो न भवति इति। लकारस्य यन् प्रत्याहारे प्रविष्टत्वात् अत्र लकारस्य लोपः असंभवः भवति। अतः संयोगान्तस्य लोपः इति सूत्रेण लकारस्य लोपः सुतरां भवितुं नार्हति। इदं वार्तिकं तु वार्तिककृता प्रत्याख्यातं खलु इति चेत् यं प्रकारमादाय वार्तिककृता वार्तिकमिदं प्रत्याख्यातं तस्मिन् पक्षेपि अत्र लकारस्य लोपः असंभव एव। कथमिति चेत् कथमिदं वार्तिकं प्रत्याख्यातम् इति वयं पश्यामः। संयोगान्तस्य लोपः इत्यस्मिन् सूत्रे झलोझलि इत्यस्मात् सूत्रात् जलः इति पदम् अपकृष्य संयोगान्तस्य जलः लोपो भवति इत्युक्त्वा यणः जल् प्रत्याहारे अप्रवेशात् लोपस्य संभव एव नास्ति। अतः यणः प्रतिषेधो वाच्य इति वार्तिकं नारम्भनीयं यणः लोपवारणार्थम् इत्युक्त्वा यणः प्रतिषेधो वाच्यः इति इदं वार्तिकं प्रत्याख्यातम्। एवं च अस्मिन् पक्षेपि लकारस्य झल् प्रत्याहारे अप्रवेशात् संयोगान्तस्य झलः लोपः इत्यर्थकेन संयोगान्तस्य लोपः इति सूत्रेणापि लकारस्य लोपः असंभव एव। अतः पक्षे अस्मिन्नपि लकारस्य लोपः न संभवति। तर्हि यदि हल् च लृ च इति अनयोः समाहारद्वन्द्वः क्रियेत तर्हि अपरेण लकारेण तत्र समासे श्रवणं भाव्यमेव, परन्तु न श्रूयते। अतः अत्र समाहारद्वन्द्वः नैव युज्यते इति अयं प्रथमः उपायः दूषितः। ङे प्रथमयोरम् इत्यादौ अमः मकारस्य लोपपरित्राणार्थं संयोगान्तस्य लोपः इत्यस्मिन् सूत्रे झलोझलि इत्यस्मात् सूत्रात् झलः इति पदम् अपकृष्टम्। अपकृष्टे सति मकारस्य झल् प्रत्याहारे अप्रवेशात् मकारस्य लोपः वार्यते, परन्तु क्वचित् अझलः अपि लोपः इष्टः वर्तते। अतः तदर्थं किं कृतं, वाक्यभेदेन व्याख्यातम् इदं सूत्रं। संयोगान्तस्य लोपो भवति इति प्रथमं वाक्यं, संयोगान्तस्य जलः लोपो भवति इति द्वितीयं वाक्यं। तर्हि प्रथमवाक्येनैव संयोगान्तस्य जलः अजलः च लोपे सिद्धे, तर्हि द्वितीयं वाक्यं किमर्थम् इति प्रश्नः। तर्हि द्वितीयवाक्यारम्भसामर्थ्यात् संयोगान्तस्य लोपः इति इदं प्रथमं वाक्यं क्वाचित् कम् इति ज्ञायते। तेन क्वचित् अजलः अपि लोपः सिद्ध्यति। तथा च अजलः अपि यणः लोपसम्भवात् हल् च लृ च इति समाहारद्वन्द्वाश्रयेणेपि संयोगान्तस्य लोपः इति प्रथमवाक्येन लकारस्य लोपः सम्भवत्येव। तथा च हलन्त्यमिति निर्देशः सूपपद्यते एव। अतः हल् च लृ च इति द्वन्द्वाश्रयेण किञ्चित् बाधकं वर्तते इति प्रथमदूषणाभिधाने किञ्चित् अस्वारस्यं वर्तते। अतएव अस्मिन् द्वितीयदूषणे द्वितीयं समाधानं प्रति अनुधावनं कृतं वर्तते। अतः द्वितीये उपाये द्वितीयं दूषणं, एवञ्च द्वितीये उपाये द्वितीयं दूषणं प्रति पूर्वस्मिन् उपाये किञ्चित् अस्वारस्य सत्त्वात् द्वितीयं दूषणं स्वीकृतं वर्तते। अत्र यः समाहारद्वन्द्वसमासः कृतः हल् च लृ च अनयोः समाहारः हल् इति, तदेतदत्र अयुक्तम्। अत्र द्वन्द्वसमास एव नोपपद्यते। अत्र कारणं तु एतत् सूत्रवाक्यार्थकाले हल् पदार्थः अप्रसिद्धः। द्वन्द्वसमासश्च सह विवक्षायां सत्याम् एव प्रवर्तते। एतत् सूत्रवाक्यार्थकाले हल् पदार्थस्य अप्रसिद्धत्वात्
सह विवक्षायाः अभावात् द्वन्द्वसमासः भवितुं नार्हत्यत्र। अतः सह विवक्षाया अभावात् नात्र द्वन्द्व प्रसक्तिः। अस्तु पाणिनेः हल् पदार्थ ज्ञानस्य सत्वात् अत्र पाणिनि दृष्ट्या हल् सह विवक्षाया सत्वात् अत्र द्वन्द्व समासः सुलभ एव इति चेत् न। पाणिनिः कदापि करिष्यमान शक्तिग्रह उपायक पदस्य तदर्थपरकत्वेन पूर्वत्र कदापि न प्रयुङ्क्ते। अन्यथा नाज्जलौ इति सूत्रोत्तरम् अनुदित सवर्णस्य च प्रत्ययः इति सूत्रेण अन्पदस्य स्वसवर्णेषु शक्तिग्रहः बोधितः वर्तते पाणिनिना। करिष्यमान शक्तिग्रह उपायक पदस्य तदर्थपरकत्वेन पाणिनिः यदि पूर्वत्र प्रयुङ्क्ते तर्हि नाज्झलौ इत्यत्रापि अनुदित सूत्रबलेन अच्छब्देन स्वसवर्णानां दीर्घानां ग्रहणे सति अच्छब्देन स्वसवर्णानां दीर्घानामपि ग्रहणे सति कुमारी शेते इत्यत्र सवर्ण दीर्घवारणाय आश्रितः वाक्यापरिसमाप्ति न्यायः विफलः स्यात्। कुमारी शेते इत्यत्र अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घः प्रवर्तते। कथम् इति चेत् कुमारी शेते इत्यत्र सवर्ण दीर्घवारणाय आश्रितः वाक्यापरिसमाप्ति न्यायः विफलः स्यात्। नाज्जलविति सूत्रे अच्प्रत्याहार घटित इकारेण दीर्घस्यापि ईकारस्य ग्रहणे अनुदित सूत्रबलेन तर्हि ईकारस्य हलां च सवर्ण संज्ञायां निषिद्धे सति अत्र कुमारी शेते इत्यत्र सवर्ण दीर्घस्य प्राप्तिरेव न। तर्हि वाक्यापरिसमाप्ति न्यायेन अत्र सवर्ण दीर्घवारण प्रयासः विफलः भवति। किंच हल् शब्दस्य लक्षणया हकार लकार मध्यपतित वर्णानां बोधसंभवात् प्राचीन व्याकरणोक्त हल् संज्ञायाः अत्रापि व्याकरणे आश्रयणेन वा अत्र हलन्त्यम् आदिरन्त्येन सहेता इत्यनयोः अन्योन्याश्रय दोषस्यैव अभावात् लश्चेति वक्तव्यमिति वार्तिकमप्यसङ्गतं स्यात्। अतः एतेषां समेषां पर्यालोचनेन करिष्यमान शक्तिग्रहोपायक पदस्य तदर्थपरकत्वेन पाणिनिः पूर्वत्र कदापि न प्रयुङ्क्ते इत्येव सिद्ध्यति। अतः हल् च लुच इत्यत्र सह विवक्षायाः असत्वात् द्वन्द्वः अयुक्त एव। एवं च द्वितीये उपाये दोषद्वयसत्वात् सह उपायः त्याज्यः भवति। तथा च प्रथमे उपायेपि दोषः अस्ति, द्वितीये उपाये च दोषः अस्ति। तथा च अन्योन्याश्रय दोष परिहाराय इमौ द्वौ उपायौ नालम्। अतः सिद्धान्ते उक्तः हलन्त्यम् इति सूत्रस्य संपूर्णस्य आवृत्तिरूपोपाय एव उचितः इति सिद्धान्तः।